ఓం శ్రీం హ్రీం క్లీం గ్లౌం గం గణపతయే నమః. వరవరద సర్వజనం మే వశమానయ స్వాహా. ఓం ఐం హ్రీం శ్రీం శ్రీమాత్రే నమః. శివశక్తైకరూపిణ్యై ఓం నమః శివాయ. ఓం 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 శ్రీ గురుభ్యో నమః. మొగిలిచర్ల వేణుగోపాల దత్తాత్రేయ స్వామినే నమ. ఓం శ్రీమాత్రే నమ. ఓం గం గం గణపతయే నమ. ఓం గం గణపతయే నమ. ఓం గం గం గణపతయే నమ. हेरम्बोपनिषत्। ओम सहनाववतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शान्तिः शान्तिः शान्तिः। अथातो हेरम्बोपनिषदं व्याख्यास्यामः। गौरी सा सर्वमङ्गला सर्वज्ञं परिसमेत्योवाच। अदीहि भगवन्नात्मविद्यां प्रशस्तां जया जन्तुर्मुच्यते मायया च। यतो दुःखाद्विमुक्तो याति लोकं परं शुभ्रं केवलं सात्विकं च। तां वै सहोवाच महानुकम्पा सिन्धुर्बन्धुभवन् भुवनस्य भोक्ता तद्दस्वैतद्गौरी सर्वात्मना त्वं माते भूयः संशयोऽस्मिन् कदाचित्। हेरम्बतत्त्वे परमात्मसारे नो वै योगान्नैव तपोबलेन नैवायुधप्रभावतो महेशि दग्धं पुरा त्रिपुरं दैवयोगात्। तस्यापि हेरम्बगुरो प्रसादाद्यथा विरिञ्चिर्गुरुडो मुकुन्दः देवस्य यस्यैव बलेन भूयः स्वं स्वं हितं प्राप्य सुखेन सर्वम्। मोदन्ते स्वे स्वे पदे पुण्यलब्धे स वै देवै पूजनीयो गणेशः प्रभुः प्रभूणामपि विघ्नराजः सिन्धूरवर्णः पुरुषः पुराणः। लक्ष्मीसहायोद्वयकुञ्जराकृतिश्चतुर्भुज चतुर्भुजश्चन्द्रकलाकलापः मायाशरीरो मधुरस्वभावस्तस्य ध्यानात् पूजनात् तत्स्वभावाः। संसारपारं मुनयोऽपि यान्ति स वा ब्रह्मा स प्रज्ञेशो हरिः सः। इन्द्रः स चन्द्रः परमः परात्मा स एव सर्वो भुवनस्य साक्षी। स सर्वलोकस्य शुभाशुभस्य तं वै ज्ञात्वा मृत्युमत्येति जन्तुः। नान्यः पन्था दुःखविमुक्तिहेतुः सर्वेषु भूतेषु गणेशमेकम्। विज्ञाय तं मृत्युमुखात् प्रमुच्यते स एवमास्ताय शरीरमेकं मायामयं मोहयतीव सर्वं स प्रत्यहं कुरुते कर्मकाले। स एव कर्माणि करोति देवो एको गणेशो बहुधा निविष्टः।
सपूजितः सन् सुमुखोऽभिभूत्वा दन्ते मुखोऽभीष्टमनन्तशक्तिः स वै बलं बलिनामग्रगण्यः पुण्यशरण्यः सकलस्य जन्तोः तमेकदन्तं गजवक्त्रमीशं विज्ञाय दुःखान्तमुपैति सद्यः लम्बोदरोऽहं पुरुषोत्तमोऽहं विघ्नान्तकोऽहं विजयात्मकोऽहं नागाननोऽहं नमतां सुसिद्धः स्कन्दाग्रगण्यो निखिलोऽहमस्मि न मेऽन्तरायो न च कर्मलोपो न पुण्यपापे मम तन्मयस्य एवं विदित्वा गणनादतत्त्वं निरन्तरायं निजबोधबीजम् क्षेमङ्करं सन्ततसौख्यहेतुं प्रयान्ति शुद्धं गणनादतत्त्वं विद्यामिमां प्राप्य गौरी महेशादवीशसिद्धिं समवापसद्यः पूज्यापरासा च जजापमन्त्रं शम्भुं पतिं प्राप्य मुदं ह्यवापा य इमां हेरम्बोपनिषदमदेते स सर्वान् कामान् लभते स सर्वपापैर्मुक्तो भवति स सर्वैर्वेदैर्ज्ञातो भवति स सर्वैर्देवैः पूजितो भवति स सर्ववेदपारायणफलं लभते स गणेशसायुज्यमवाप्नोति य एवं वेद इत्युपनिषत्। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। ॐ गं गणपतये नमः इति हेरम्बोपनिषत्सम्पूर्णम्। अथ गणेश स्थापिन्युपनिषत् अद्य करिष्ये नमः। अथ गणेशपूर्वतापिन्युपनिषत्। गणेशं प्रमथाधीशं निर्गुणं सगुणं विभुं योगिनो यत्पदं यान्ति तं गौरीनन्दनं भजे। ॐ नमो वरदाय विघ्नहर्त्रे। अथातो ब्रह्मोपनिषदं व्याख्यास्यामः। ब्रह्मादेवानां सवितुः कवीनां ऋषिर्विप्राणां महिषो मृगाणां धाता वसूनां सुरविसृजानां नमो ब्रह्मणे अधर्वपुत्राय मीढुषे। दाता देवानां प्रथमं हि चेतो मनोवनानीव मनसा कल्पयद्यः। नमो ब्रह्मणे ब्रह्मपुत्राय तुभ्यं ज्येष्ठाय धर्वपुत्राय धन्विने। ॐ प्रजापतिः प्रजा असृजत ता सृष्टा अब्रुवन् कथमन्नाद्या अभवन्निति सत्रेधाव्यभजत् भूर्भुवस्वरिति सतपोतप्यत स ब्रह्मा स विष्णुः स शिवः स प्रजापतिः सेन्द्रः सोऽग्नेः समभवत् स तूष्णीं मनसा ध्यायन् कथमिमे अन्नाद्यास्युरिति सोऽपश्यदात्मानात्मानं गजरूपधरं देवं शशिवर्णं चतुर्भुजं यतो वा इमानि भूतानि
जायन्ते यतो यवायन्ति यत्रैव यन्ति च तदेतदक्षरं परं ब्रह्म एतस्माज्जायते प्राणो मनः सर्वेन्द्रियाणि च खं वायुरापो ज्योतिः पृथिवी विश्वस्य धारिणी पुरुष ये वेदं विश्वं तपो ब्रह्म परामृतमिति सोऽस्तुवत नमो ब्रह्मणेभ्यो नमो वेदेभ्यो नम ऋषिभ्यो नम कुलेभ्यः प्रकुल्येभ्यो नमः सवित्रे प्रसवित्रे नमो भोज्याय प्रकृष्टाय कपर्दिने चक्राय चक्रधरायान्नायान्नपतये शिवाय सदाशिवाय तुर्याय तुरीयाय भूर्भुवः स्वः पतेरायस्पते वाजिपते गोपते रुद्यजुस्सामाधर्वाङ्गिरः पते नमो ब्रह्मपुत्रायेति सो ब्रह्मविद्वरदो अस्म्यहमिति स प्रजापतिरब्रवीत् कथमिमेन् अन्नाद्यास्युरिति सहोवाच ब्रह्मपुत्रस्तपस्तेपे सिद्धक्षेत्रे महायशोः स सर्वस्य वक्ता सर्वस्य ज्ञातासीति सहोवाच तपस्यन्तं सिद्धारण्ये भृगुपुत्रं पृच्छध्वमिति ते प्रत्याययुः सहोवाच किमेतदिति ते होतुः कथं वयमन्नाद्या भवाम इति स तूष्णीं मनसा ध्यायन् कथमिमे अन्नाद्यास्युरिति स एतमानुष्ठुभं मन्त्रराजमपश्यत् यदिदं किञ्च सर्वमसृजतः तस्मात् सर्वानुष्टुभमित्याचक्षते यदिदं किञ्च अनुष्टुभावा इमानि भूतानि जायन्ते अनुष्टुभा जातानि जीवञ्च अनुष्टुभं प्रयञ्चभिसंविशन्ति तस्यैषा भवति अनुष्टुप्रथमा भवत्यनुष्टुभुत्तमा भवति वाग्वा अनुष्टुभ्वाचैव प्रयन्ति वाचैवोदन्वोद्यन्ति परमा वा येषा छन्दसां यदनुष्टुप् सर्वमनुष्टुप् एतं मन्त्रराजं यः पश्यति स पश्यति स भुक्तिं मुक्तिं च विन्दति तेन सर्वज्ञानं भवति तदेतन्निदर्शनं भवति एको देवः प्रापको यो वसूनां श्रिया दुष्टः सर्वतो भद्र एषः मायादेवो बलगहनो ब्रह्मारातिस्थं देवमीडे दक्षिणास्यं पातु न इन्द्रक्षुमन्तं चित्रं ग्राभं संघृभाय महाहस्ते दक्षिणेन इति सहस्रकृत्वस्तुष्टाव अथा पश्यन्महादेवं श्रिया दुष्टं मदोत्कटं सनकादिमहायोगी वेदविद्भिरुपासितं द्रुहिणादिमदेवेश षट्पदालिविराजितं लसत्कर्णं महादेवं गजरूपधरं शिवं सहोवाच वरदोऽस्मीति स तूष्णीं मनसा वह्रे स तदेति होवाच तदेष श्लोकः स संस्तुतो दैवतदेव सूनुः सुतं
भृगोर्वाक्यमुवाच तुष्टः अवेहि मां भार्गववक्रतुण्डमनाथनादं त्रिगुणात्मकं शिवम् अद तस्य षडङ्गानि प्रादुर्बभूवुः स होवाच जपद्वमानुष्टुभं मन्त्रराजषट्पदं षडक्षरम् इति यो जपति स भूतिमान् भवतीति यूयमन्नाद्या भवेयुरिति तदेतन्निदर्शनं गणानां त्वा गणनादं सुरेन्द्रं कविं कवीनामतिमेधविग्रहम् ज्येष्ठराजं वृषभं केतुमेकं सानः शृण्वन्नोतिभिः सीदशाश्वते ते होतुः कथमानुष्टुभं मन्त्रराजमभिजानीम इति स एतमानुष्टुभं षट्पदं मन्त्रराजकदयाञ्चक्रे स साम भवति ऋग्वै गायत्री यजुरुष्टिगनुष्टुप् साम स आदित्यो भवति ऋग्वै वसुर्यजुरुद्रा सामादित्या इति स षट्पदो भवति साम वै षट्पदः स सागरां सप्तद्वीपां सपर्वतां वसुन्धरां तत्साम्नः प्रथमं पादं जानीयाद्रायस्पोषस्य दातेति तेन सप्तद्वीपाधिपो भवति भूः पतित्वं च गच्छति यक्षगन्धर्वाप्सरो गणसेवितमन्तरिक्षं द्वितीयं पादं जानीयान्निधि दातेति तेन धनदादिकाष्ठापतिर्भवति भुवः पतित्वं च गच्छति वसुरुद्रादित्यैः सर्वैर्देवैः सेवितं दिवं तृतीयं पादं जानीयादन्नदोमत इति तेन देवाधिपत्यं स्वः पतित्वं च गच्छति ऋग्यजुस्सामाधर्वाङ्गिरोगण सेवितं ब्रह्मलोकं तुर्यं पादं जानीयाद्रक्षोहण इति तेन देवाधिपत्यं ब्रह्माधिपत्यं च गच्छति वासुदेवादिचतुर्व्यूहसेवितं विष्णुलोकं तत्साम्नः पंचमं पादं जानीयाद्बलगहन इति तेन सर्वदेवाधिपत्यं विष्णुलोकाधिपत्यं च गच्छति ब्रह्मस्वरूपं निरञ्जनं परमव्योम्निकं तत्साम्नः षष्ठं पादं जानीयात् तेन वक्रतुण्डाय हुमिति यो जानीयात् सोऽमृतत्वं च गच्छति सत्यलोकाधिपत्यं च गच्छति ऋग्यजुस्सामाधर्वाश्चत्वारः पादा भवन्ति राजस्पोषस्य दाता चेति प्रथमः पादो भवति ऋग्वै प्रथमः पादः निधिदातान्नदोमत इति द्वितीयः पादः यजुर्वै द्वितीयः पादः रक्षोहणो वो बलगहन इति तृतीयः पादः साम वै तृतीयः पादः वक्रतुण्डाय हुमिति चतुर्थः पादः अधर्वश्चतुर्थः पादोऽधर्वश्चतुर्थः पाद इति गणेशपूर्वतापिन्युपनिषत्सु प्रथमोपनिषत् सम्पूर्णम्। ॐ स होवाच प्रजापतिरग्निर्वै वेदायुधं सर्वं विश्वानि भूतानि विराट् स्वराट् सम्राट् तत्साम्नः प्रथमं पादं जानीयादृग्यजुस्सामाधर्वरूपः सूर्योऽन्तरादित्ये हिरण्मयः पुरुषस्तत्साम्लोदितीयं पादं जानीयात् यवोषधीनां प्रभविता तारापतिः सोमस्तत्साम्नस्तृतीयं पादं जानीयात् यो ब्रह्मा तत्साम्नश्चतुर्थं पादं जानीयात्
यो हरिस्तत्साम्नः पञ्चमं पादं जानीयात् यस्य वः स परं ब्रह्म तत्साम्नोऽन्त्यं पादं जानीयात् यो जानीते सोऽमृतत्वं च गच्छति परं ब्रह्मैव भवति तस्मादिदमानुष्टुभं दशाम यत्र कच्छिन्ना चष्टे यदि दातुमपेक्षते पुत्राय शुश्रूषवे दास्यत्यन्यस्मै शिष्याय वेति तस्य हि षडङ्गानि भवन्ति ॐ हृदयाय नमः शिरसे स्वाहा शिखायै वषट् कवचाय हुं नेत्रत्रयाय वौषटु अस्राय फडिति प्रथमं प्रथमेन द्वितीयं द्वितीयेन तृतीयं तृतीयेन चतुर्थं चतुर्थेन पञ्चमं पञ्चमेन षष्ठं षष्ठेन प्रत्यक्षरमुभयतो मायालक्ष्मीश्च भवति माया वा एषा वै नायकी सर्वमिदं सृजति सर्वमिदं रक्षति सर्वमिदं संहरति तस्मान्मायामेतां शक्तिं वेद स मृत्युं जयति स पाप्मानं तरति स महतीं श्रियमश्नुते सोऽभिवादी षट्कर्म संसिद्धो भवत्यमृतत्वं च गच्छति मीमांसन्ते ब्रह्मवादिनो ह्रस्वा दीर्घा वा प्लुता वेति यदि ह्रस्वा भवति सर्वपाप्मानं सरत्यमृतत्वं च गच्छति यदि दीर्घा भवति महतीं श्रियमाप्नुयादमृतत्वं च गच्छति यदि प्लुता भवति ज्ञानवान् भवत्यमृतत्वं च गच्छति तदेतदृषिणोक्तं निदर्शनं स एं पाहि य रुजीषीतरुद्रः सश्रियं लक्ष्मीमौपलाम्बिकां गां षष्ठीं च यामिन्द्रसेनेत्युत आहुस्तां विद्यां ब्रह्मयोनिस्वरूपां तामिहायुषे शरणं प्रपद्ये क्षीरोदर्णवशायिनं कल्पद्रुमादस्थितं वरदं व्योमरूपिणं प्रचण्डदण्डदोर्दण्डं वक्रतुण्डस्वरूपिणं पार्श्वादस्थितकामधेनुं शिवोमातनयं विभुं रुक्माङ्बरनिभाकाशं रक्तवर्णं चतुर्भुजं कपर्दिनं शिवं शान्तं भक्तानामभयप्रदम् उन्नतप्रपदाङ्गुष्ठं गूढगुल्भं सपार्ष्णिकं पीनजङ्गं गूढजानुं स्थूलोरुं प्रोन्नमत्कटिं निम्ननाभिं कम्बुकण्ठं लम्बोष्टं लम्बनासिकम् सिद्धिभूद्युभयाश्लिष्टं प्रसन्नवदनाम्बुजम् इति संसर्गः अदछन्दो दैवतम् अनुष्टुप्छन्दो भवति द्वात्रिंशदक्षरानुष्टुभ भवति अनुष्टुभा सर्वमिदं सृष्टमनुष्टुभा सर्वमुपसंहृतम् शिवो मायुतः परमात्मा वरदो देवता देहोऽसुः कथं शिवो मायुत इति सहोवाच भृगुपुत्रः प्रकृतिपुरुषमयो हि स धनध इति प्रकृतिर्माया पुरुषः शिव इति सोऽयं विश्वात्मा देवतेति तदेतन्निदर्शनम् इन्द्रो मायाभिः पुरुहूत ईडे सर्वो विश्वं मायया स्विद्धदार सोजते शेते मायया चिद्गुहायां विश्वं न्यस्तं विष्णुरेको विजज्ञे तदेतन्मायाहं समयी देवानां सर्वेषां वा एतद्भूतानामाकाशः परायणं सर्वाणिह
वायुमानि भूतान्याकाशादेव जायन्ते जातानि एवं चाकाशं प्रयञ्चभिसंविशन्ति तस्मादाकाशं बीजं शिवो विद्यात् तदेतन्निदर्शनं हंसः वसुरन्तरिक्षसद्धोता वेदिषद तिथिर्दुरोणसत् नृषद्वरसद्धृत सद्योमसदब्जागोजा ऋतजा अद्रिजा ऋतं बृहदिति अधाधिष्ठानं मध्ये बिन्दुं त्रिकोणं तदनु ऋतुगणं वसुदलं द्वादशारं षोडशकर्णिकेति मध्ये बीजात्मकं देवं यजेत् वामदक्षिणे सिद्धिर्बुद्धिः अग्रे कामदुघा घटकोडे सुमुखादयः षड्विनायकाः वसुदले वक्रतुण्डाद्यष्टविनायकाः द्वादशारे बटुको वामनो महादशकमहोदरो सुभद्रो मालीवरो रामभूमा शिवः स्कन्दोरङ्गे तद्बाह्ये अनिमादिसिद्धयः षोडशारे दिक्पाला सायुधा इति अधप्रसारः ययेतेन चतुर्देषु पक्षयोरुभयोरपि लक्षं जुहुयादपूर्वाणां तत्क्षणात् धनधो भवेत् सिद्धौ धनं त्रिमासन्तो जुह्वदग्नावनं यधेः तावजुह्वत् पृथुकान्हि साक्षात् वै श्रवणो भवेत् उच्चाटयेद्विभीतैश्च मारयेद्विषवक्वृक्षजैः वश्याय विद्वान्दनार्धी मोदकैर्हुनेत् एवं ज्ञात्वा कृतकर्मा भवतीति इति गणेशपूर्वतापिन्युपनिषद्द्वितीयोपनिषत् सम्पूर्णम् अधहोवाच भृगुपुत्रस्तन्त्रं विजिज्ञासितव्यमिति मूले शून्यं विजानीया शून्यं वै परं ब्रह्म तत्र सतारं समायं सामन्यसेत्रिरेकं भवति त्रयो हि मे लोकास्त्रयो हि मे वेदाः ऋग्वैभुः सामाया भवति यजुर्वै भुवः सौ शिवो भवति साम वै स्वः स हिरण्यगर्भो भवति षट्कोणं भवति षट् हि मे लोका षड्धा ऋतवो भवन्ति तत्र तारमाया रमामारविश्वेश धरणीक्रमाण्यस्येत् अष्टपत्रं भवत्यष्टाक्षरा गायत्री भवति ब्रह्मगायत्रीं न्यसेत् द्वादशपत्र भवति द्वादशादित्या भवन्ति ते सर्वा भवन्ति सर्वान्यात्वादित्यलोकमश्नुते षोडशपत्रं भवति षोडशकलो वै पुरुषो वर्णोः वै पुरुषः स लोकाधिष्ठितो भवत्यनुष्टु वै पुरुषः स होवाच भृगुपुत्र एतमानुष्टुभं मन्त्रराजं साङ्गं सप्रश्रुतिकं समायं साधिष्ठानं सतन्त्रं यो जानाति स भूतिमान् भवति सोऽमृतत्वं च गच्छति ओमृतत्वं च गच्छतीति इति गणेशपूर्वतापिन्युपनिषत्सु तृतीयोपनिषत् इत्याधर्वणीया गणेशपूर्वतापिन्युपनिषत् समाप्ता
अथ गणेशोत्तरदापिन्युपनिषत् ओमित्येकाक्षरं ब्रह्मेदं सर्वं तस्योपव्याख्यानं सर्वं भूतं भव्यं भविष्यति भविष्यदिति सर्वमोङ्कार एव एतच्छान्यच्च त्रिकालातीतं तदपोङ्कार एव सर्वं ह्येतद्गणेशोऽयमात्मा ब्रह्मेति सोऽयमात्मा चतुष्पात् जागरितस्थानो बहिः प्रज्ञः सप्ताङ्ग एकोनविंशतिमुखः ओलभुग्वैश्वानरः प्रथमः पादः स्वप्नस्थानो अन्तःप्रज्ञः सप्ताङ्गः एकोनविंशतिमुखः प्रविव्यक्तभुक् तैजसो द्वितीयः पादः यत्र सुप्तो न कञ्चन कामं कामयते न कञ्चन स्वप्नं पश्यति तत्सुषुप्तं सुषुप्तिस्थान एकीभूतः प्रज्ञानगण एवानन्दभुक्चेतोमुखः प्राज्ञस्तृतीयः पादः एष सर्वेश्वर एष सर्वज्ञ एषोऽन्तर्यामी एष योनिः सर्वस्य प्रभवाप्ययौ भुजौ वाप्ययैः भूतानां नान्तः प्रज्ञं न बहिः प्रज्ञं नोभयतः प्रज्ञं न प्रज्ञं नाप्रज्ञं न प्रज्ञानघनमदृष्ट अदृष्टमव्यवहार्यमग्राह्यमलक्षण अचिन्त्यमव्यपद्येस्य मैकात्म प्रत्ययसारं प्रपत्सोपशमं शिवमाशिममद्वैतं चतुर्दं मन्यन्ते स गणेशम् आत्मा विज्ञेयः तदोज्ज्वलो विद्या तत्कार्यहीनः स्वात्मबन्धरहितः सर्वदोषरहित आनन्दरूपः सर्वाधिष्ठानः तन्मात्रो निरस्ता विद्या तमो मोहमेवेति संभाव्यां जाहमों तत्सत् परं ब्रह्म विष्णुराजश्चिदात्मकः सोऽहमों तद्विनायकं परं ज्योति रसोऽहमित्यात्मानमादाय मनसा ब्रह्मणैकीकुर्यात् विनायकोऽहमित्येतत्तत्तत्तत्तत्तत्तत्ततः प्रवदन्ति ये न ते संसारिणो नूनं प्रमोदो वै न संशयः इत्युपनिषत् एवं वेद स मुख्यो भवतीति याज्ञवल्क इति एतदेव परं ध्यानमेतदेव परं तपः विनायकस्य ज्ञानं पूजनं भवमोचनम् अश्वमेधसहस्राणि वाजपेयशतानि च एकस्य ध्यानयोगस्य कलां षोडशीम् इति गणेशोत्तरतापिन्युपनिषत्तु प्रथमोपनिषत् ॐ स विष्णुः स शिवः स ब्रह्मा सेन्द्रः स सूर्यः स वायुः सोऽग्निः स ब्रह्मायमात्मनि सर्वदेवाय आत्मनि भूताय आत्मन इति मन्यन्ते ॐ सोऽहं ॐ सोऽहं ॐ सोऽहमिति ॐ ब्रह्मन् ॐ ब्रह्मन्निति ॐ शिवं ॐ शिवमिति तं गणेशमिद श्रेष्ठम् ॐ गणानां त्वा गणपतेः सप्रियाणां त्वा प्रियपतिः सनिधीनां त्वा निधिपतिः ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् ॐ तद्गणेशः ॐ सद्गणेशः ॐ परं गणेशः ॐ ब्रह्मगणेशः ॐ गणनाकारो नादः एतत्सर्वो नादः सर्वाकारो नादः एतदाकारो नादः महान्नादः स गणेशो न महान् भवति सोऽणुर्भवति स वङ्घ्यो भवति स मुख्यो भवति स पूज्यो भवति रूपवान् भवति अरूपवान् भवति द्वैतो भवति अद्वैतो भवति स्थावरस्वरूपवान् भवति जङ्गमस्वरूपवान् भवति सचेतन विचेतनो भवति सर्वं भवति
स गणेशो अव्यक्तो यो अन्वनुर्यः श्रेष्ठ स वै वेगवत्तरः अह्रस्वाह्रस्वाह्रस्वच्छ अतिह्रस्वातिह्रस्वातिह्रस्वच्छ अस्थूलास्थूलास्थूलश्च ॐ न वायुर्नाग्निर्नाकाशो नापः पृथिवी न च न दृश्यं न दृश्यं न दृश्यं न शीतं नोष्टं न वर्षं च न पीतं न पीतं न पीतं न श्वेतं न श्वेतं न श्वेतं न रक्तं न रक्तं न रक्तं न कृष्णं न कृष्णं न कृष्णं न कृष्णं न कृष्णं न रूपं न नाम न गुणं न प्राप्यं गणेशं मन्यन्ते सशुद्धः सशुद्धः सशुद्धो गणेशः सब्रह्म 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 गणेशः सशिवः सशिवः सशिवो गणेशः इंद्रो गणेशो विष्णुर्गणेशः सूर्यो गणेश एतत्सर्वं गणेशः स निर्गुणः स निरहङ्कारः स निर्विकल्पः स निरीहः स निराकार आनन्दरूपस्तेजोरूपम् अनिर्वाच्यमप्रमेयः पुरातनो गणेशो निगद्यते स आद्य सोऽक्षरः सोऽनन्त सोऽव्ययो महान् पुरुषः तत्शुद्धं तच्छबलं ततः प्रकृतिमहत्तत्त्वानि जायन्ते ततश्चाहङ्कारादि पञ्चतन्मात्राणि जायन्ते ततः पृथ्वप्ते पृथ्वी पृथ्वप्तेजो वाज्याकाश पञ्चमहद्भूतानि जायन्ते पृथिव्यावोषधयवोषधीभ्यो मन्नाद्रेतस्ततः पुरुषस्ततः सर्वं ततः सर्वं ततः सर्वं ततः सर्वं जगत् सर्वाणि भूतानि जायन्ते देवानुजायन्ते ततश्च जीवन्ति देवानुजीवन्ति यज्ञानुजीवन्ति सर्वं जीवति स गणेश आत्मा विज्ञेयः इत्युपनिषत् य एवं वेद स मुख्यो भवतीति याज्ञवल्क इति गणेश्वरतापिन्युपनिषद् द्वितीयोपनिषत् ओं गणेशो वै ब्रह्म तद्विद्यात् यदिदं किञ्च सर्वं भूतं भव्यं जायमानं च तत्सर्वमित्याचक्षते अस्मान्नातः परं किञ्चित् या वै वेद स वेद ब्रह्म ब्रह्मैवोवाप्नोति तत्सर्वमित्याचक्षते ब्रह्म विष्णुआदिगणानामीश भूतमित्याह तद्गणेश इति तत्परमित्याह यमीते नाप्नुवन्ति पृथिवी सुवच्चायुवति सदोषाः यद्वैवाद् नाक्रामति मनसा सह अग्निर्न पृथ्वी न तेजो न वायुर्न व्योम न जलमित्याहमेनेन्द्रियं न शरीरं न नाम न रूपं न शुक्लं न रक्तं न पीतं न कृष्णमिति न जाग्रन्न स्वप्नो न सुषुप्तिर्न वै तुरीया तत्शुद्धमप्राप्यमप्राप्यं च अज्ञेयं चाज्ञेयं च विकल्पासहिष्णु तत्सशक्तिकं वज गजवक्त्रं गजाकारं जगदेवावरुन्धे देवमनन्त शेषैर्दिशमनन्तकरैर्दो व्योमानन्त जठरैर्महीमन अनन्तपादैः स्वतेजसा बाह्यान्तरीयं व्याप्य तिष्ठतीत्याह तद्वै परं ब्रह्म गणेश इत्यात्मानं मन्यन्ते तद्वै सर्वतः पश्यति स्वनः किञ्चित् किञ्चित् तददर्श ततो वै सोऽहमभूत् नैकाकितायुक्तेति गुणान्निर्ममी नामीरजः स वै ब्रह्मा मुखात् तत्स्वं तत्मुखात् सत्त्वं स वै विष्णुः नयनात्तमः स वै हरः ब्रह्माणमुपदिशति स्म ब्रह्मन् कुरु सृष्टिं ब्रह्मोवाच नाहं वेद्मि गणेश उवाच मद्देहे
ब्रह्माण्डान्तर्गतं विलोकय तथा विधामेव कुरु सृष्टिम् अथ ब्रह्मजन्मद्वारेण ब्रह्माण्डान्तर्गतं विलोकयति स्म समुद्रान् सरितः पर्वतान् वनानि महीं दिवं पातालं च नरान् पशून् मृगान् नागान् हयान् गोव्रजान् सूर्याश्चन्द्रमसो नक्षत्राण्यग्नीन् वायून् दिशस्ततो वै सृष्टिमचीकरत् ततश्चात्मानमिति मन्यते स्म न वै मत्तः परं किञ्चिदहमेव सर्वस्येष इति यावद्वदति तावत् क्रूरा अजायेरन् महद्देहादिह्वया भुवं लीलिहाना तं श्राव्याप्ताकाशमहश्चब्दा ब्रह्माणं हन्तु मुद्युक्ताः तान् दृष्ट्वाभिव्यत्तत्संस्मार ततश्चाग्रे कोटिसूर्यप्रतीकाशमानन्दरूपं गजवक्त्रं विलोकयति स्म तुष्टावाधगणेश्वरं त्वं निर्माताक्ष्माभृतां सरितां सागराणां स्थावराणां जङ्गमानां च त्वत्तः परतरं किञ्चिन्नैवास्ति जगतः प्रभो कर्ता सर्वस्य विश्वस्य पातसंहारकारकः भवानिदं जगत्सर्वं व्याप्त्यैव परितिष्ठति एते स्तुत्वा ब्रह्माणं तदुवाच ब्रह्मं तपस्वेत्युक्तान्तर्थिते तस्मिन् ब्रह्मा तपश्चचार क्रेयस्वतीत्वेष्वनेहः सुतपसि स्थिते ब्रह्मणि पुरोभूत्वोवाच प्रसन्नोऽहं वरान् वरय ऋत्वैवं वचोन्मील्य नयनी यावत् पुरः पश्यति तावत् गणेशं ददर्श स्तौति स्म त्वां ब्रह्मा त्वं विष्णुत्वं हरस्त्वं प्रजापतिस्त्वम् इन्द्रस्त्वं सूर्यस्त्वं सोमस्त्वं गणेशः त्वया व्याप्तं चराचरं त्वद्रुतेन न हि किञ्चन ततश्च गणेश उवाच त्वं चाहं च न वै भिन्नौ कुरु सृष्टिं प्रजापते शक्तिं गृहाणं मद्दत्तां जगत्सर्जनकर्मणि ततो वै गृहीतायां तस्त्वा ब्रह्मणः सृष्टिरजायत ब्रह्मणो वै मुखाजज्ञे बाह्वोः क्षत्रमूर्ध्वोर्वैश्यः पद्म्यां शूद्रश्चक्षुषो वै सूर्यो मनश्चन्द्रमाग्निर्वै मुखात् प्राणाद्वायुर्नाभेर्व्योम तेष्णोद्यैः पद्म्या भूमिर्दिशः श्रोत्रात् तथा लोकान् कल्पयन्निति ततो वै सत्त्वमुवाच त्वं वै विष्णुः पाहि जगत्सर्वं विष्णुरुवाच न मे शक्तिः सोवाच गृहाणि मां विद्यां ततो वै सत्त्वं तामादाय जगत्पाति स्म हरमुवाच कुरु हर संहारं जगद्धरणाद्धरो भव हरश्चात्मानमित्यवैति स्म न वै मत्परं किञ्चिद्विश्वस्यादिरहं हर इति गर्वं दधौ यावत् तावद्व्याप्तं व्योमगजवक्त्रैः महच्छब्दैर्हरं हर्तुमुद्युक्तैः हरो वै विलोक्य रुदति स्म रोदनाद्रुद्रसंज्ञः ततस्तं पुरुषं मृत्वा तुष्टावत्वं ब्रह्मा त्वं कर्ता त्वं प्रधानं त्वं लोकान् सृजसि रक्षसि हरसि विश्वाधारस्त्वमास्मनाधारो अनाधेयो अनिर्देश्यो अप्रतर्क्यो व्याप्येदं सर्वं तिष्ठसीति स्तवनाद्विनायकं
ददस्य ततश्च तं नाम गणेश उवाच कुरु हरहरणं तद्वै संहर्ता अभूद्रुद्रः ये य एवं वेद स गणेशो भवति इत्युपनिषत् इति गणेशोत्तरदापिन्युपनिषत् तृतीयोपनिषत्।